छिन्नम छिन्नम पुनरपि पुनः चंदनम चारुगंधम। अरे घृष्टं घृष्टं पुनरपि पुनः चंदनम चारुगंधम दग्धम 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 पुनरपि पुनः चंदनम चारुगंधम न प्राणन्ते प्रकृति विकृतिर् जायते युत्तमानाम् न प्राणन्ते प्रकृति विकृतिर् जायते युत्तमानाम्। सर्वान् प्रणम्यम्। विश्वविश्वं हृदि निधाय उत्तमानाम् प्रकृति ही। तत्र विकृतिर् न भवति, विकृति ही कदापि न आगच्छति। विकृतम् मनः न भवति। यः प्रकृति ही, यः स्वभावः, तत्र कदापि ते विकृतियुक्ताः न भवन्ति, स्वभावपरिवर्तिताः ते न भवन्ति। एषः सिद्धान्तः। सिद्धान्तस्य पुष्टीकरणं स्वाभाविकतया उदाहरणेन भवति। अत्र एकम् उदाहरणं कविः चन्दनतरोः विषये वदति। चन्दनस्य स्वभावः शीतलता, चन्दनस्य स्वभावः सुरभिः च सुगन्धं च, एतदुभयं सदा सर्वदा सर्वथा चन्दनतरुः प्रयच्छति। क्लिष्टः अपि चन्दनतरुः वृक्षः, दुःखितः अपि चन्दनवृक्षः, कदापि स्वकीयं स्वभावं न मुञ्चति। उदाहरणं सर्वप्रथमं चन्दनवृक्षं विलोक्य, चन्दनवृक्षस्य वयं कर्तनं कुर्मः। कर्तनावसरेपि चन्दनतरुः सुगन्धिम् एव प्रयच्छति, कर्तनकर्तुः अपि हस्तौ शस्त्रं तत्रस्थं सम्पूर्णं च वातावरणं सुगन्धमयं भवति, यतो हि सज्जनानां स्वभावः। सज्जनाः दुःखिताः भवन्ति, तथापि सज्जनाः कदापि गालिदानं ताडनं च कृतं कुमतिभिर्जनैः क्षन्तव्यमेव सर्वेषाम्। एषः स्वभावः, एषा प्रकृतिः, तत्र विकृतिर्न समागच्छति। तस्य वृक्षस्य अर्थात् चन्दनवृक्षस्य कर्तनानन्तरं वयं विलेपनाय अर्चनाय तिलकाद्यर्थे तस्य घर्षणं कुर्मः, पाषाणोपरि घर्षणं कुर्मः। घर्षणेपि चन्दनतरुः
शीतलताम घर्षणे भी सुरभिम एव प्रयच्छति। अतएव कवि कथयति कि छिन्नोपि चंदन तरुर्न जहाति गंधम, घृष्टोपि चंदन तरुर्न जहाति गंधम। घर्षणानंतरम अल्पियः खंडः यदा तदा तस्य खंडस्य वयं प्रज्वालनं कुर्मः। तत्रापि दग्धोपि चंदन तरुर्न जहाति गंधम, यतो हि तस्य स्वभावः एव। प्रकृतौ विकृतिर्न सज्जनाः कदापि विकृतिं न गच्छन्ति, क्षारयुक्तं यत् जलं तत् क्षारयुक्तं जलं पित्वापि मेघः सुमधुरं आस्वाद्यं तज्जलं निर्मलं जलं मेघः अस्मभ्यं प्रयच्छति। संसारेपि तथा समाजस्थ समाजद्वारा समाजस्थिताः ये के इति न वदामि, किन्तु ये महात्मनां सज्जनानां महात्म्यं न जानन्ति ते गालिदानं वाक्ताडनं किं किम् आचरणं कुर्वन्ति तत्सर्वमपि ते तदुक्तं तत्कृतं तदाचरितं तत्सर्वमपि यथा क्षारयुक्तं जलं परिवर्तयति अमृतं जलं निर्मापयति मेघः तद्वत् अमृतैः वचनैः संसारं सुभाषिरवचोभिः संसारं महात्मनः अभिषिञ्चन्ति। स्वक्रियायां कदापि विकृतिं न कुर्वन्ति, ते विकृतिं न धारयन्ति, यतो हि प्राणान्तेपि विकृतिं न गच्छन्ति, स्वभावः हि स्वभावो हि तेषां तथा। अतः कथितम् अन्ते च न प्राणान्ते प्रकृति विकृतिर्जायते ह्युत्तमानाम्। एकवारं श्लोकम् उक्त्वा विरमामि। छिन्नोपि चन्दन तरुर् न जहाति गन्धम्, घृष्टोपि चन्दन तरुर् न जहाति गन्धम्, दग्धोपि चन्दन तरुर् न जहाति गन्धम्, न प्राणन्ते न प्राणन्ते प्रकृति विकृतिर् जायते युत्तमानाम्। न प्राणन्ते प्रकृति विकृतिर् जायते ह्युत्तमानाम्। न प्राणन्ते प्रकृति विकृतिर् जायते ह्युत्तमानाम्।